ಎಲ್ರಿಗೂ ನಮಸ್ಕಾರ ಆದಿಶಕ್ತಿ ತಾಯಿಯನ್ನು ಪರಮ ಕಲ್ಯಾಣಿ ಅಂತ ಕರೀತಾರೆ ಯಾಕಂದ್ರೆ ಅವರು ಭಕ್ತರ ಜೀವನದಲ್ಲಿ ಕಲ್ಯಾಣಕರ ಘಟನೆಗಳೇ ನಡೆಯುವ ರೀತಿ ನೋಡ್ಕೊಳ್ತಾರೆ ಪರಮ ಕಲ್ಯಾಣಿ ತಾಯಿಯ ಈ ಮಂತ್ರವನ್ನು ಇವತ್ತು ಭಕ್ತಿಯಿಂದ ಕೇಳಿದ್ರೆ ಅನೇಕ ಶುಭ ಫಲಗಳು ದೊರೆಯುತ್ತವೆ ದುರ್ಗುಣ ದೂರವಾಗ್ತದೆ ಲಾಭವಾಗ್ತದೆ ನವಗ್ರಹ ದೋಷಗಳು ಪರಿಹಾರವಾಗ್ತವೆ ಮತ್ತು ಧಾನ್ಯಾಭಿವೃದ್ಧಿ ಆಗ್ತದೆ ಮಂತ್ರ ಕೇಳುವ ಮೊದಲು ಈ ಮಂತ್ರದ ಅರ್ಥವನ್ನು ತಿಳ್ಕೊಳ್ವಾ ನಮಃ ಪರಮ ಕಲ್ಯಾಣಿ ಗುಣಸಂಚಯ ಮೂರ್ತೆಯೇ ಅಂದ್ರೆ ಶುಭ ಫಲಗಳನ್ನು ಕೊಡುವ ಎಲ್ಲ ಸದ್ಗುಣಗಳನ್ನು ಹೊಂದಿರುವ ತಾಯಿಗೆ ನನ್ನ ನಮಸ್ಕಾರಗಳು ಅಂತ ತತಃ ಕಲು ಸಮತ್ಪನ್ನಂ ಜಗತ್ವಯ್ಯವ ಲೀಯತೆ ಅಂದ್ರೆ ಯಾರಿಂದ ಜಗತ್ತು ಉತ್ಪತ್ತಿಯಾಗಿ ಯಾರಲ್ಲಿ ಅದೇ ಜಗತ್ತು ಲೀನವಾಗುತ್ತದೋ ಅಂತಹ ತಾಯಿಗೆ ನನ್ನ ನಮಸ್ಕಾರಗಳು ಅನ್ನುವುದು ಈ ಮಂತ್ರದ ಅರ್ಥ ನಿನ್ನೆ ನಾನು ಕೇಳಿದ ಪ್ರಶ್ನೆ ನಂದಿದೇವರು ಯಾವ ದೇವರ ಅಂಶ ಅಂತ ಈ ಪ್ರಶ್ನೆಗೆ ಸರಿ ಉತ್ತರ ಸಿ ಶಿವದೇವರ ಅಂಶ ಸರಿ ಉತ್ತರ ಕೊಟ್ಟವರಲ್ಲಿ ಒಬ್ಬರ ಹೆಸರು ಅರುಣ್ ಮಾದೇಗೌಡ ಅರುಣ್ ಅವರೇ ಈ ಮಂತ್ರವನ್ನು ಭಕ್ತಿಯಿಂದ ಪೂರ್ತಿ ನೂರ ಎಂಟು ಬಾರಿ ಕೇಳಿ ಅಂತ ಹೇಳ್ತಾ ಇವತ್ತಿನ ಪ್ರಶ್ನೆಯನ್ನು ನೋಡ್ವಾ ಸಂಚಯ ಎಂದರೇನು ಎ ಹೋಗುವುದು ಬಿ ಒಟ್ಟುಗೂಡಿಸುವುದು ಸಿ ಬರುವುದು ಡಿ ಬೇರೆ ಬೇರೆಯಾಗುವುದು ಈ ಪ್ರಶ್ನೆಗೆ ಸರಿ ಉತ್ತರ ಕೊಟ್ಟವರಲ್ಲಿ ಒಬ್ಬರ ಹೆಸರನ್ನು ನಾಳಿನ ವಿಡಿಯೋದಲ್ಲಿ ಹೇಳ್ತೇನೆ ಬನ್ನಿ ಈಗಯೇ ಶಕ್ತಿಶಾಲಿ ಬನ್ನಿ ಈಗಯೇ ಶಕ್ತಿಶಾಲಿ ಪರಮ ಕಲ್ಯಾಣಿ ಮಂತ್ರವನ್ನು ನೂರ ಎಂಟು ಬಾರಿ ಭಕ್ತಿಯಿಂದ ಕೇಳುವ ಅದಕ್ಕಿಂತ ಮುಂಚೆ ಜೈ ಪರಮ ಕಲ್ಯಾಣಿ ತಾಯಿ ಅಂತ ಕಮೆಂಟ್ ಮಾಡಿ ಚಾನೆಲಿಗೆ ಹೊಸಬ್ರಾಗಿದ್ದರೆ ಚಾನಲನ್ನು ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡಿ ಹತ್ತಿರ ಇರುವ ಬೆಲ್ ಬಟನ್ ಪ್ರೆಸ್ ಮಾಡಿ ಆಲ್ ಅನ್ನುವ ಆಪ್ಷನನ್ನು ಸೆಲೆಕ್ಟ್ ಮಾಡಿ नमः परमकल्याणी गुणसञ्चयमूर्तये ततः कलुषमुत्पन्नं जगत्त्वय्येवलीयते नमः परमकल्याणी गुणसञ्चयमूर्तये ततः कलुषमुत्पन्नं जगत्त्वय्येवलीयते नमः परमकल्याणी गुणसञ्चयमूर्तये ततः कलुषमुत् उत्पन्नं जगत्त्वय्येव लीयते नमः परमकल्याणी गुणसञ्चयमूर्तये ततः कलुषमुत्पन्नं जगत्त्वय्येव लीयते नमः परमकल्याणी गुणसञ्चयमूर्तये ततः कलुषमुत्पन्नं जगत्त्वय्येवलीयते नमः परमकल्याणी गुणसञ्चयमूर्तये ततः कलुषमुत्पन्नं जगत्त्वय्येवलीयते नमः परमकल्याणी गुणसञ्चयमूर्तये ततः कलुषमुत्पन्नं जगत्त्वय्येवलीयते नमः परमकल्याणी गुणसञ्चयमूर्तये ततः कलुषमुत् उत्पन्नं जगत्त्वय्येव लीयते नमः परमकल्याणी गुणसञ्चयमूर्तये ततः कलुषमुत्पन्नं जगत्त्वय्येव लीयते नमः परमकल्याणी गुणसञ्चयमूर्तये ततः कलुषमुत्पन्नं जगत्त्वय्येव लीयते नमः परमकल्याणी गुणसञ्चयमूर्तये ततः कलुषमुत्पन्नं जगत्त्वय्येवलीयते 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 नमः परमकल्याणी गुणसञ्चयमूर्तये ततः कलुषमुत्पन्नं जगत्त्वय्येव लीयते नमः परमकल्याणी गुणसञ्चयमूर्तये ततः कलुषमुत्पन्नं जगत्त्वय्येव लीयते नमः परमकल्याणी गुणसञ्चयमूर्तये ततः खलु समुत् उत्पन्नं जगत्त्वय्येव लीयते नमः परमकल्याणी गुणसञ्चयमूर्तये ततः कलुषमुत्पन्नं जगत्त्वय्येव लीयते नमः परमकल्याणी गुणसञ्चयमूर्तये ततः कलुषमुत्पन्नं जगत्त्वय्येव लीयते नमः परमकल्याणी गुणसञ्चयमूर्तये ततः कलुषमुत्पन्नं जगत्त्वय्येवलीयते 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 नमः परमकल्याणी गुणसञ्चयमूर्तये ततः कलुषमुत्पन्नं जगत्त्वय्येव लीयते नमः परमकल्याणी गुणसञ्चयमूर्तये ततः कलुषमुत्पन्नं जगत्त्वय्येव लीयते नमः परमकल्याणी गुणसञ्चयमूर्तये ततः कलुषमुत् उत्पन्नं जगत्त्वय्येवलीयते नमः परमकल्याणी गुणसञ्चयमूर्तये ततः कलुषमुत्पन्नं जगत्त्वय्येव लीयते नमः परमकल्याणी गुणसञ्चयमूर्तये ततः कलुषमुत्पन्नं जगत्त्वय्येव लीयते नमः परमकल्याणी गुणसञ्चयमूर्तये ततः कलुषमुत्पन्नं जगत्त्वय्येवलीयते नमः परमकल्याणी गुणसञ्चयमूर्तये ततः कलुषमुत्पन्नं जगत्त्वय्येवलीयते नमः परमकल्याणी गुणसञ्चयमूर्तये ततः कलुषमुत् उत्पन्नं जगत्त्वय्येव लीयते नमः परमकल्याणी गुणसञ्चयमूर्तये ततः कलुषमुत्पन्नं जगत्त्वय्येव लीयते नमः परमकल्याणी गुणसञ्चयमूर्तये ततः कलुषमुत्पन्नं जगत्त्वय्येव लीयते नमः परमकल्याणी गुणसञ्चयमूर्तये ततः कलुषमुत्पन्नं जगत्त्वय्येवलीयते नमः परमकल्याणी गुणसञ्चयमूर्तये ततः कलुषमुत्पन्नं जगत्त्वय्येव लीयते नमः परमकल्याणी गुणसञ्चयमूर्तये ततः कलुषमुत्पन्नं जगत्त्वय्येव लीयते नमः परमकल्याणी गुणसञ्चयमूर्तये ततः कलुषमुत्पन्नं जगत्त्वय्येवलीयते नमः परमकल्याणी गुणसञ्चयमूर्तये ततः कलुषमुत्पन्नं जगत्त्वय्येव लीयते नमः परमकल्याणी गुणसञ्चयमूर्तये ततः कलुषमुत्पन्नं जगत्त्वय्येवलीयते नमः परमकल्याणी गुणसञ्चयमूर्तये ततः कलुषमुत्पन्नं जगत्त्वय्येवलीयते नमः परमकल्याणी गुणसञ्चयमूर्तये ततः कलुषमुत् उत्पन्नं जगत्त्वय्येव लीयते नमः परमकल्याणी गुणसञ्चयमूर्तये ततः कलुषमुत्पन्नं जगत्त्वय्येव लीयते नमः परमकल्याणी गुणसञ्चयमूर्तये ततः कलुषमुत्पन्नं जगत्त्वय्येव लीयते नमः परमकल्याणी गुणसञ्चयमूर्तये ततः कलुषमुत्पन्नं जगत्त्वय्येवलीयते नमः परमकल्याणी गुणसञ्चयमूर्तये ततः कलुषमुत्पन्नं जगत्त्वय्ये वीयते नमः परमकल्याणी गुणसञ्चयमूर्तये ततः कलुषमुत् उत्पन्नं जगत्त्वय्येव लीयते नमः परमकल्याणी गुणसञ्चयमूर्तये ततः कलुषमुत्पन्नं जगत्त्वय्येवलीयते नमः परमकल्याणी गुणसञ्चयमूर्तये ततः कलुषमुत्पन्नं जगत्त्वय्येवलीयते नमः परमकल्याणी गुणसञ्चयमूर्तये ततः कलुषमुत्पन्नं जगत्त्वय्येव लीयते नमः परमकल्याणी गुणसञ्चयमूर्तये ततः कलुषमुत्पन्नं जगत्त्वय्येव लीयते नमः परमकल्याणी गुणसञ्चयमूर्तये ततः कलु समुत् उत्पन्नं जगत्त्वय्येव लीयते नमः परमकल्याणी गुणसञ्चयमूर्तये ततः कलुषमुत्पन्नं जगत्त्वय्येव लीयते नमः परमकल्याणी गुणसञ्चयमूर्तये ततः कलुषमुत्पन्नं जगत्त्वय्येव लीयते नमः परमकल्याणी गुणसञ्चयमूर्तये ततः कलुषमुत्पन्नं जगत्त्वय्येवलीयते नमः परमकल्याणी गुणसञ्चयमूर्तये ततः कलुषमुत्पन्नं जगत्त्वय्येवलीयते नमः परमकल्याणी गुणसञ्चयमूर्तये ततः कलुषमुत् उत्पन्नं जगत्त्वय्येवलीयते नमः परमकल्याणी गुणसञ्चयमूर्तये ततः कलुषमुत्पन्नं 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 जगत्त्वय्येव लीयते नमः परमकल्याणी गुणसञ्चयमूर्तये ततः कलुषमुत्पन्नं जगत्त्वय्येव लीयते नमः परमकल्याणी गुणसञ्चयमूर्तये ततः कलुषमुत्पन्नं जगत्त्वय्येव लीयते नमः परमकल्याणी गुणसञ्चयमूर्तये ततः कलुषमुत्पन्नं जगत्त्वय्येवलीयते नमः परमकल्याणी गुणसञ्चयमूर्तये ततः कलुषमुत्पन्नं जगत्त्वय्येवलीयते नमः परमकल्याणी गुणसञ्चयमूर्तये ततः कलुषमुत्पन्नं जगत्त्वय्येव लीयते नमः परमकल्याणी गुणसञ्चयमूर्तये ततः कलुषमुत्पन्नं जगत्त्वय्येव लीयते नमः परमकल्याणी गुणसञ्चयमूर्तये ततः कलुषमुत्पन्नं जगत्त्वय्येव लीयते नमः परमकल्याणी गुणसञ्चयमूर्तये ततः कलुषमुत्पन्नं जगत्त्वय्येवलीयते नमः परमकल्याणी गुणसञ्चयमूर्तये ततः कलुषमुत्पन्नं जगत्त्वय्ये वीयते नमः परमकल्याणी गुणसञ्चयमूर्तये ततः कलुषमुत् उत्पन्नं जगत्त्वय्येव लीयते नमः परमकल्याणी गुणसञ्चयमूर्तये ततः कलुषमुत्पन्नं जगत्त्वय्येव लीयते नमः परमकल्याणी गुणसञ्चयमूर्तये ततः कलुषमुत्पन्नं जगत्त्वय्येव लीयते नमः परमकल्याणी गुणसञ्चयमूर्तये ततः कलुषमुत्पन्नं जगत्त्वय्येवलीयते नमः परमकल्याणी गुणसञ्चयमूर्तये ततः कलुषमुत्पन्नं जगत्त्वय्येवलीयते नमः परमकल्याणी गुणसञ्चयमूर्तये ततः कलुषमुत्पन्नं जगत्त्वय्येव लीयते नमः परमकल्याणी गुणसञ्चयमूर्तये ततः कलुषमुत्पन्नं जगत्त्वय्येव लीयते नमः परमकल्याणी गुणसञ्चयमूर्तये ततः कलुषमुत्पन्नं जगत्त्वय्येवलीयते नमः परमकल्याणी गुणसञ्चयमूर्तये ततः कलुषमुत्पन्नं जगत्त्वय्येवलीयते नमः परमकल्याणी गुणसञ्चयमूर्तये ततः कलुषमुत्पन्नं जगत्त्वय्ये वीयते नमः परमकल्याणी गुणसञ्चयमूर्तये ततः कलुषमुत् उत्पन्नं जगत्त्वय्येव लीयते नमः परमकल्याणी गुणसञ्चयमूर्तये ततः कलुषमुत्पन्नं जगत्त्वय्येव लीयते नमः परमकल्याणी गुणसञ्चयमूर्तये ततः कलुषमुत्पन्नं जगत्त्वय्येवलीयते नमः परमकल्याणी गुणसञ्चयमूर्तये ततः कलुषमुत्पन्नं जगत्त्वय्येवलीयते नमः परमकल्याणी गुणसञ्चयमूर्तये ततः कलुषमुत्पन्नं जगत्त्वय्येवलीयते नमः परमकल्याणी गुणसञ्चयमूर्तये ततः कलुषमुत्पन्नं जगत्त्वय्येव लीयते नमः परमकल्याणी गुणसञ्चयमूर्तये ततः कलुषमुत्पन्नं जगत्त्वय्येव लीयते नमः परमकल्याणी गुणसञ्चयमूर्तये ततः कलुषमुत्पन्नं जगत्त्वय्येव लीयते नमः परमकल्याणी गुणसञ्चयमूर्तये ततः कलुषमुत्पन्नं जगत्त्वय्येवलीयते नमः परमकल्याणी गुणसञ्चयमूर्तये ततः कलुषमुत्पन्नं जगत्त्वय्येवलीयते नमः परमकल्याणी गुणसञ्चयमूर्तये ततः कलुषमुत् उत्पन्नं जगत्त्वय्येवलीयते नमः परमकल्याणी गुणसञ्चयमूर्तये ततः कलुषमुत्पन्नं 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 जगत्त्वय्येव लीयते नमः परमकल्याणी गुणसञ्चयमूर्तये ततः कलुषमुत् त्पन्नं जगत्त्वय्येव लीयते नमः परमकल्याणी गुणसञ्चयमूर्तये ततः कलुषमुत्पन्नं जगत्त्वय्येव लीयते नमः परमकल्याणी गुणसञ्चयमूर्तये ततः कलुषमुत्पन्नं जगत्त्वय्येव लीयते नमः परमकल्याणी गुणसञ्चयमूर्तये ततः कलुषमुत्पन्नं जगत्त्वय्येवलीयते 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 नमः परमकल्याणी गुणसञ्चयमूर्तये ततः कलुषमुत्पन्नं जगत्त्वय्ये वलीयते नमः परमकल्याणी गुणसञ्चयमूर्तये ततः कलुषमुत् उत्पन्नं जगत्त्वय्येव लीयते